नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी स्टार्लिंग आमसॉन लियोक् प्रभृतीनि अन्ताराष्ट्र उपग्रह शृङ्खला केन्द्राणि विरुध्य कोटिशः डॉलर प्रतीक्षमाण अनन्तनिक्षेपसाध्यतायुक्त उपग्रह शृङ्खला पद्धतिः प्रवृत्तिपथम् आनेतुं रिलयन्स् संघः मुकेश अंबानी महोदयस्य जियो प्लाट्फॉर्म संघः एव द्विवर्षाभ्यन्तरे अस्य निर्णयस्य पश्चात् प्रवर्तते। उपग्रहाणां रूपकल्पना विक्षेपणं यूसर टर्मिनल प्रभृति विषयाः एव द्विवर्षाभ्यन्तरे सज्जीकरिष्यन्ति। विदेश उपग्रह शृङ्खलानाम् आश्रयत्वम् ऊनत्वं कृत्वा राष्ट्रस्य विवरसाङ्केतिक स्वकार्यतां डिजिटल परमाधिकारं च अनेन संरक्षितुं शक्यते। भारतराष्ट्रे एव विकासित उपग्रह शृङ्खला राज्यस्य सुरक्षा निरीक्षण संविधानं प्राथमिक सौकर्यं च दृढीकर्तुम् अनेन शक्यते। केरलराज्ये क्षीरस्य एकाधिकारी मिल्मा क्षीरसङ्घः प्रति लीटर् क्षीरस्य 4 रूप्यकाणि वर्धापयितुं निश्चिताय। विधानसभा निर्वाचन पश्चात्तले एव मूल्यवर्धना प्रक्रिया स्थगितः आसीत्। मे मासस्य 6 दिनात् परं विषये निर्णयः अजायत। नूतनमूल्यक्रमः मे मासस्य 20 दिनात् प्रभृति प्राबल्ये भविष्यति। धन्यवादः।